येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यः नमो ऋषिभ्यो मुनिभ्यो गुरुभ्यः। इतः प्राग् वयं तृतीयार्थे इति सूत्रस्य व्याख्यां पठन्तः स्मः। तृतीयार्थे बालमनोरमा तृतीया विभक्त्यर्थे यः अनु इति अस्ति तस्य कर्मप्रवचनीयम् इति नामधेयं भवति इति तस्य सूत्रस्य अधीतः। तृतीयार्थः नाम तृतीयाविभक्तेः अर्थः। तृतीयाविभक्तेः अर्थाः यद्यपि बहवः सन्ति तथापि अत्र सहयुक्ते प्रधाने इति सूत्रेण या तृतीया विहिता, यस्मिन् अर्थे तृतीया विहिता सैव तृतीया अत्र स्वीक्रियते, स एव अत्र तृतीयायाः अर्थः नाम इति बोधितं। तत्र हेतवः अपि दर्शिताः। यदि कारकतृतीयां स्वीकरोति सः अणु इत्यस्य नाम तृतीयार्थः नाम अणु इत्यस्य करणकारकं कर्तृकारकम् इति यदि अर्थं स्वीकुर्वन्ति तथापि तत्र न सङ्घटते। कुतः? उपपदविभक्तेः कारकविभक्तिर्बलीयसे इति न्यायेन सर्वदा उपपदं विभक्तिं बाधित्वा कारकविभक्तिरेव प्रबला भवति इति कृत्वा तत्र एतस्याः किञ्चित् प्रयोजनमेव नास्ति कर्मप्रवचनीयसंज्ञायाः इति। येनाङ्गविकारः इत्यनेन या तृतीया विधीयते सापि न स्वीक्रियते, यतोहि अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति परिभाषाधारेण अनन्तरं सूत्रक्रमे यः समीपे विद्यमानः अन्यस्यापेक्षया तस्यैव विधिर्वा निषेधो वा भवति इति कृत्वा कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रेण या द्वितीया विधीयते सा सहयुक्ते प्रधाने इत्यस्यैव बाधिका, न तु येनाङ्गविकारः इति सूत्रस्य इत्येतावद् अधीतम्। अनन्तरं नदीमन्ववसिता सेना इति उदाहरणं दर्शितं। तस्य व्याख्यां वदति नद्या सह सम्बद्धा साहित्यं द्वितीयार्थः अणुः तद्योतकः इति भावः, न तु अवसितशब्दस्य अवपूर्वात् श्व अन्तकर्मणि इति धातोः उत्पन्नत्वात् कथम् उक्तार्थलाभः इत्यतः। नदीम् अन्ववसिता सेना, नदीम् अन्ववसिता सेना नाम नद्या सह सम्बद्धा सेना इत्यर्थः। नद्या सह सम्बद्धा सेना, कः अर्थः नद्या सह सम्बद्धा सेना नाम इति चेत् यावती नदी वर्तते तया नद्या इयं सेना सम्बद्धा अस्ति। एवं नदीम् अन्वसन्ति जनाः इति वा, नदीम् अनुवसन्ति अन्ये केऽपि, नदीम् अनुवसति नागर्यः अथवा तथा यथा कथञ्चिदपि या नद्या सह सम्बद्धाः वर्तन्ते, नदी परिवाहकप्रान्ते वसन्ति इति तस्य अर्थः भवति। तथा अत्रापि नदीम् इति द्वितीया या वर्तते सा द्वितीया तृतीयार्थबोधिका। तृतीयार्थः अपि कः वर्तते? साहित्यम् इति अर्थः। अतः नद्या सह सम्बद्धा अर्थात् नद्या सह वर्तमाना सेना इति अर्थः। साहित्यं द्वितीयार्थः अणुः तद्योतकः। साहित्यं द्वितीयार्थः अणुः तद्योतकः नाम नदीम् अन्ववसिता सेना इति वाक्ये अणु इति यः अस्ति सः तृतीयार्थे तस्य कर्मप्रवचनीयसंज्ञा भवति इति खलु पूर्वम् अधीतं। तृतीयार्थः यः वर्तते सः वस्तुतः द्वितीया विभक्तेः अर्थः। नदीम् अत्र विद्यमाना या द्वितीया तस्याः द्वितीयायाः अर्थः भवति साहित्यम् इति अर्थः। अणु इति किं करोति? अणु इति यः वर्तते सः तम् अर्थं द्योतयति, विद्यमानमेव अर्थं प्रकाशयति, अर्थस्तु द्वितीयायाः वर्तते इति वदति।
ननु अवसितशब्दस्य अवपूर्वात् शोऽन्तकर्मणि इति धातोः उत्पन्नत्वात् कथम् उक्तार्थलाभः इत्यतः नदीम् अन्ववसिता सेना इति खलु वाक्यं तस्मिन् वाक्ये अन्ववसिता इति अस्ति अनु अवसिता अनु इति कर्मप्रवचनीयसंज्ञकः अवसिता इति यदस्ति अवसिता तत्र अव इति उपसर्गः सिता इत्यत्र धातुः वर्तते शो इति धातुः वा इति आदौ धातुः कः इति विचारं करोतु आशङ्कते एवम् अत्र सिता इति क्तान्तं यदस्ति तत्र धातुः शो इति धातुः इति विचिन्त्य प्रश्नः क्रियते अवसिता इति यः शब्दः अवपूर्वकः शो धातुः तस्मात् क्त प्रत्ययः इति यदि चिन्तयन्ति तर्हि वाक्यस्य यः अर्थः उक्तः सम्बद्धा सेना इति अवसिता नाम सम्बद्धा इति यः अर्थः उक्तः सः अर्थः कथं घटते इति प्रश्नः समाधानम् अतः मूले उक्तमेवम् अत्र शो इति धातुर्नास्ति कः तर्हि शीबन्धने इति धातुः कः धातुः शीबन्धने इति धातुः तस्मात् क्त इति प्रत्ययः कृतः तर्हि सित शो धातुर्वा शी धातुर्वा आदौ मूर्धन्यषकारः श्रूयते कथं सीता इति दन्त्यसकारः इति कदाचित् संशयः स्यात् धातुप्रक्रियायाम् इदं सर्वमपि आयाति धातोः आदौ विद्यमानस्य मूर्धन्यषकारस्य दन्त्यसकारादेशः भवति इति कश्चन नियमः अस्ति धात्वादेः शः सः इति सूत्रम् धातोः आदौ विद्यमानस्य षकारस्य स इति आदेशः भवति अतः एव ष्ठा गतिनिवृत्तौ तस्य किं रूपं भवति स्था इति भवति तथा शो अन्तकर्मणि अस्य सो इति भवति एवं शिव इति धातुः षकारस्य मूर्धन्यः सिव सीव्यति इति रूपाणि भवन्ति तथा शी अत्रापि शी इति अवशिष्टः तत्र मूर्धन्यस्य दन्त्यसकारादेशः भवति चेत् सि इति भवति तेन सितः अतः अवपूर्वकः शीय इति धातुः शीय धातोः प्रयोगः बन्धनार्थे वर्तते अतः तस्मात् क्त इति प्रत्ययः कृतः तेन अवसिता इति निष्पन्नं तस्य अर्थः सम्बद्धा इति शीय धातोः बन्धनमर्थश्चेत् अवसिता इत्यस्य सम्बन्ध इति अर्थः कथम् इति प्रश्नः पुनः समाधानं वदति उपसर्गबलेन सम्बन्धवृत्तेः अस्मात् क्तप्रत्ययः इत्यर्थः उपसर्गबलेन अव इति उपसर्गबलेन शीय धातोः तप्रत्ययः कृतः यः तस्य समुदायस्य अर्थः भवति कः सम्बन्धमिति अर्थः कथम् उपसर्गबलेन इति वदति उपसर्गबलेन सम्बन्धवृत्तेः अस्मात् नाम शीय धातोः अव शीय इति समुदायात् क्त इति प्रत्ययः कृतः इति अत्र यदवश्यं पुनः पुनः लक्ष्यस्य ज्ञापकं तदेव न लक्षणं किन्तु सकृज्ञापकमपि यथा यं कमण्डलुना भवान् अद्राक्षेत् सः छात्रः सकृदेव हि कमण्डलुपानिर्दृष्टः तस्य कमण्डुर्लक्षणमिति अनुर्लक्षणमिति इत्यत्र भाष्ये स्पष्टं तेन व्याप्यत्वात्मकलिङ्गमेव अत्र लक्षणम् इति न भ्रमितव्यम् इदं सर्वम् श्रीबन्धने तावदेव उक्तं बालमनोरमायाम् इतोपि अधिकं वदति भवतु पश्यामः किमिति अत्र यद् अवश्यं पुनः पुनः लक्ष्यस्य ज्ञापकं तदेव न लक्षणं किन्तु सकृज्ञापकमपि कः अस्य अर्थः लक्षणं नाम ज्ञापकम् इति खलु ज्ञातं येन किञ्चित् कस्यचित् विषयस्य ज्ञापनं भवति तस्मिन् विषये लक्षणं भवति इति पूर्वम् अधीतम् इदं लक्षणं सर्वदा दृश्यमानं भवेत् वा
अथवा कदाचित् सकृद्दृष्टं चेदपि लक्षणत्वेन स्वीक्रियते वा इति प्रश्नः। पूर्वम् उक्तम् एकम् उदाहरणं काकवत् देवदत्तगृहम् इति। काकवत् नाम सर्वदा काकः तस्मिन् देवदत्तस्य गृहे एव उपविशति वा, अन्यद् गृहं न गच्छति वा, गृहान्तरे नोपविशति वा? उपविशति। नाम काकवत् देवदत्तगृहम् इति देवदत्तस्य गृहस्य ज्ञापने काकस्य विद्यमानत्वं तस्मिन् काले लक्षणत्वेन उक्तं, यतोहि तदा काकः तस्मिन् गृहे दृष्टः। एवं सकृद्दृष्टश्चेदपि तस्य लक्षणत्वेन ग्रहणं भवति इति वदति। यदवश्यं पुनः पुनः लक्ष्यस्य ज्ञापकं तदेव लक्षणं न, अपि तु सकृज्ञापकमपि। यथा कमण्डलुना भवान् अद्राक्षीत् सः छात्रः। कमण्डलुना भवान् अद्राक्षीत्, सकृदेव हि कमण्डलुपानि दृष्टः, तस्य कमण्डलुः लक्षणमिति अनुर्लक्षणे इत्यत्र भाष्ये स्पष्टम्। कश्चन छात्रः कमण्डलुपानिः सकृदेव दृष्टः, नाम तस्य हस्ते कमण्डलुः एकवारमेव दृष्टः, तथापि तत्र कमण्डलुपानिः छात्रः यम् अद्राक्षीत् भवान् सः छात्रः, कमण्डलुना भवान् यमद्राक्षीत् सः छात्रः। अत्र कमण्डलुः इति यः वर्तते छात्रस्य हस्ते सः सकृदेव दृष्टः, तथापि तस्य लक्षणत्वेन व्यवहारः, तस्य कमण्डलुः लक्षणम् इति। इदं सर्वं कुत्र स्पष्टम्? अनुर्लक्षणे इत्यत्र भाष्ये स्पष्टं। तेन व्याप्यत्वात्मकलिङ्गमेवात्र लक्षणम् इति न भ्रमितव्यम्। सर्वदा दृश्यमानमेव लक्षणम् इति न, सकृद्दृष्टमपि तत्र लक्षणं भवितुमर्हति इति अनेन सिद्धम् इति बोधयति। अग्रे हीने द्योत्ये अनुः प्राग्वत् अनुहरिं सुराः हरेर्हीनाः इत्यर्थः। हीने अर्थे द्योत्ये नाम हीनार्थे द्योत्ये अणु इत्यस्य का संज्ञा भवति? कर्मप्रवचनीयमिति संज्ञा भवति। प्राग्वत् नाम कर्मप्रवचनीयसंज्ञा भवति। अनुहरिं सुराः हरेः हीनाः इत्यर्थः। अनुहरिं सुराः नाम हरेः हीनाः। एतस्य व्याख्यां पश्यामः। हीने द्योत्ये, निकर्षे द्योत्ये इत्यर्थः। हीनः इति भावेक्तः। हीनशब्दस्य व्युत्पत्तिं प्रदर्शयति अधुना। हीन इति कथं निष्पन्नम् इति चेत् ओहाक् त्यागे इति धातुः। ओहाक् त्यागे इति धातुः त्यागार्थकः अयं जुहोत्यादिगणे अस्ति। ओ वर्णस्य ककारस्य च इत्संज्ञा भवति। हा इति अवशिष्टः। तस्मात् क्त इति प्रत्ययः कृतः। क्ता प्रत्यये त इति अवशिष्टः। अयं धातुः यः वर्तते ओहाक् इति ओकार इत्संज्ञकः इति कारणेन तस्मात् यः क्ता प्रत्ययः कृतः तस्य तकारस्य नकारादेशः भवति। एवं हा इति आकारस्य ईकारादेशः, तेन च हीन इति निष्पन्नम्। अनुः प्राग्वत् कर्मप्रवचनीयसंज्ञा इत्यर्थः। अनुहरिं सुराः, अत्र निकृष्टभावः अनुद्योत्यः। निकृष्टभावः अनुद्योत्यः द्वितीयार्थः तदाह। हरेः हीनाः, हरेः इति षष्ठी प्रतियोगितायां हरिप्रतियोगिक निकर्षवन्तः इत्यर्थः उपोधिके च। हरिम् अनुहरिं सुराः इति वाक्यम्। अत्र अणु इति यद्वर्तते तस्य कर्मप्रवचनीयमिति नामधेयं। किमर्थं? हीनार्थः अत्र द्योत्यते इति कारणेन हीने इति सूत्रेण कर्मप्रवचनीयसंज्ञा, कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया विभक्तिश्च। अतः हरिम् इति द्वितीयान्तं दृश्यते। अत्र हीनत्वं नाम किं? निकर्षणं। निकर्षे द्योत्ये इति पूर्वम् उक्तं। निकर्षः नाम निकृष्टम् इति आन्ध्रभाषायाम् अन्यस्मिन् अर्थे प्रसिद्धं। हीनं
अवर इति अत्र अर्थः। निकृष्टभावः अनुद्योत्यः द्वितीयार्थः। अत्र अनुहरिं सुराः इति प्रयोगे हरिम् इति या द्वितीया अस्ति तस्य अर्थः निकृष्ट इति अर्थः। तस्मिन् अर्थे द्योते अनु इत्यस्य कर्मप्रवचनीयसंज्ञा कर्मप्रवचनीययुक्ते द्वितीया। कः अर्थः? हरेः हीनाः इत्यर्थः। अनन्तरम् उपोधिके च अधिके हीने च द्योत्ये उपा इति अव्ययं प्राक् संज्ञं स्यात्। अधिके सप्तमी वक्ष्यते हीने उपहरिं सुराः। एतावता अनुसम्बद्धसूत्राणि समाप्तानि। त्रीणि सूत्राणि पठितानि। अनुर्लक्षणे तृतीयार्थे हीने अनु इत्यस्य हेतुलक्षणे हेतुः अपि लक्षणमपि यदि अस्ति तर्हि तस्य कर्मप्रवचनीयसंज्ञा। अनन्तरं तृतीयार्थः वर्तते चेत् कर्मप्रवचनीयसंज्ञा। तृतीयार्थः नाम तत्रापि साहित्यमर्थः सहयुक्ते प्रधाने इति सूत्रेण या तृतीया विधीयते सः अर्थः। हीने द्योते हीनार्थे द्योते अपि कर्मप्रवचनीयसंज्ञा इति एतावता अधीतम्। अनन्तरं किं वदति? उप इति विषये वदति। उपोधिके च इत्यनेन हीने इत्यस्यापि अनुकर्षणं भवति, अनुवृत्तिर्भवति। तेन उप इत्यस्य अधिके अर्थे हीने च अर्थे का संज्ञा भवति? कर्मप्रवचनीयसंज्ञा भवति। कस्य? उप इत्यस्य। अधिके हीने च द्योत्ये उप इत्यव्ययं प्राक् संज्ञं स्यात्। अधिके सप्तमी वक्ष्यते हीने उपहरिं सुराः। उपोधिके चकारात् हीने इति समुच्चीयते। उपोधिके च इति सूत्रे च इत्यनेन पूर्वं यदुक्तं तस्य समुच्चयः। अतः उप इत्यस्य अधिके हीने च कर्मप्रवचनीयसंज्ञा। तदाह अधिके हीने च इति। आधिक्ये निकर्षे च इत्यर्थः। प्राक् संज्ञं प्रागुक्तकर्मप्रवचनीयसंज्ञकम् इत्यर्थः। अधिके संज्ञाविधातं न द्वितीयार्थम् इत्याह। उप इत्यस्य अधिके अर्थे हीने च अर्थे कर्मप्रवचनीयसंज्ञा इति खलु उक्तम्। कर्मप्रवचनीयसंज्ञायाः प्रयोजनं किमिति पठितं पूर्वम्। कर्मप्रवचनीयसंज्ञायाः किं प्रयोजनम्? किं प्रयोजनम्? कर्मप्रवचनीयसंज्ञायाः प्रयोजनं द्वितीया विभक्तिः। गतिसंज्ञाभावः उपसर्गसंज्ञाभावः इति तदपि अस्ति। पुनश्च द्वितीया विभक्तिः कर्मप्रवचनीययुक्ते द्वितीया इत्यपि तत्र प्रयोजनमस्ति इति ज्ञातं खलु। अत्रापि उप इत्यस्य कर्मप्रवचनीयसंज्ञा अस्ति चेत् कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रेण द्वितीया विभक्तिः स्यात् इति आशङ्क्य समाधानं वदति। आधिक्ये अर्थे द्वितीया विभक्तिविधानं न अपि तु सप्तमी विभक्तिर्विधीयते तदनन्तरं वक्ष्यते इति वदति। अधिके सप्तमी वक्ष्यते। यस्मादधिकं यस्य च ईश्वरवचनम् इति एकं सूत्रं सप्तमी विभक्तिविधाने आगमिष्यति। तत्र सप्तम्याः विधानात् आधिक्ये अर्थे सप्तमी भवति। अतः हीने अर्थे एव कर्मप्रवचनीयसंज्ञायां सत्यां द्वितीया भवति इति वदति। यस्मादधिकम् इत्यनेन कर्मप्रवचनीयसंज्ञाकार्यं सप्तमी वक्ष्यते। यस्मादधिकम् इत्यादिना सूत्रेण कर्मप्रवचनीयसंज्ञायां सत्याम् उपयोगे सप्तमी विभक्तिर्भवति इति वक्ष्यते। हीने इति उदाहरणं वक्ष्यते इति शेषः। उपहरिं सुराः।
हरेः हीनाः उपहरिं सुराः नाम हरेः हीनाः इत्यर्थः हरेः हीनाः नाम पूर्वं यथा पठितं तथैव अत्रापि अर्थः ज्ञेयः अनन्तरं सूत्रम् लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इदं सूत्रं पूर्वमपि अस्माभिः असकृत् दृष्टम् अनेनापि कर्मप्रवचनीयसंज्ञा एव विधीयते केषां प्रति परि अनु एतेषाम् अत्र भ्रान्तिः न कार्या प्रति परि अनु अव इति चिन्तयेयुः तथा नास्ति प्रति परि अनु एतेषां त्रयाणां द्वन्द्वसमासः बहुवचने निर्देशः अतः यथा शम्भुः शम्भु शम्भवः तथा प्रतिपर्यनवः प्रतिपर्यनु इति द्वन्द्वसमासे कृते निष्पन्नं रूपं त्रयः सन्ति इति कृत्वा बहुत्वविवक्षा तेन प्रतिपर्यनवः शम्भवः इव रूपं वर्तते तर्हि प्रति परि अनु एतेषां त्रयाणामपि कर्मप्रवचनीयम् इति नामधेयं भवति केषु अर्थेषु लक्षण इत्थं भूताख्यान भाग वीप्सा एतेषु अर्थेषु लक्षण इत्थं भूताख्यान भाग वीप्सा येषु अर्थेषु विषयभूतेषु प्रत्यादयः उक्तसंज्ञाः स्युः लक्षणे वृक्षं प्रति वृक्षं परि वृक्षम् अणु विद्योतते विद्युत् वृक्षं प्रति विद्योतते विद्युत् वृक्षं परि विद्योतते विद्युत् वृक्षमणु विद्योतते विद्युत् इति उदाहरणम् लक्षणं नाम किमिति एतावता असकृत् दृष्टम् अस्माभिः लक्षणं नाम किं पठितम् किम् अधीतं लक्षणं नाम किल हेतुः वा चिह्नं ज्ञापकं तत् तस्मिन् अर्थे विद्यमानस्य प्रति परि अनु एतस्य एकैकस्य कर्मप्रवचनीयमिति नामधेयम् उदाहरणं वृक्षं प्रति विद्योतते विद्युत् वृक्षं परि विद्योतते विद्युत् वृक्षम् अनु विद्योतते विद्युत् इति अत्र वृक्षम् इति लक्षणं वर्तते तस्मिन् अर्थे द्योत्ये प्रति परि अनु एतेषां त्रयाणामपि कर्मप्रवचनीयम् इति नामधेयं कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया विभक्तिश्च कृता अनन्तरम् इत्थं भूताख्याने इत्थं भूताख्यानं नाम इत्थम् अस्य अर्थः भवति अयं प्रकारः इत्थं प्रवृत्तम् इति वदन्ति खलु नाम अयं प्रकारः एवं प्रकारेण प्रवृत्तम् इति तथा अयं प्रकारः इत्थं भूतः नाम प्राप्तः इत्थं भूता नाम एतं प्रकारं प्राप्तवान् तादृशः अर्थः कञ्चित् प्रकारं प्राप्तः इति इत्थं भूत इत्यस्य अर्थः आख्यात नाम आख्यायते अनेन इति आख्यान इत्थं भूताख्यान इति अस्ति खलु इत्थम् इति तद्धितान्तम् इत्थम् इति शब्दस्य अर्थः अयं प्रकारः इति भूतः नाम प्राप्तः इति अर्थः आख्यान नाम आख्यायते इति आख्यानम् इत्थं भूताख्यानं नाम इत्थं भूतस्य आख्यानम् इत्थं भूताख्यानम् कः अर्थः प्रकारविशेषनिरूपकम् इति अर्थः प्रकारविशेषं प्राप्तवत् इति तन्निरूपयति यत् तत् इत्थं भूताख्यानम् इति उच्यते प्रकारविशेषं प्राप्तम् इति येन उच्यते इति निरूपणमेव इत्थं भूताख्यानम् इति अर्थः उदाहरणं भक्तः विष्णुं प्रति भक्तः विष्णुम् अनु भक्तः विष्णुं परि इति अत्र उदाहरणं भक्तः
विष्णुं प्रति भक्तः विष्णुम् अनु भक्तः विष्णुं परि कथम् अत्र प्रति परि अनु एतेषाम् इत्थं भूताख्याने कर्मप्रवचनीयसंज्ञा कर्मप्रवचनयुक्ते द्वितीया भक्तः भक्तः नाम कः अर्थः भक्तिः अस्य अस्ति अस्य हृदये भक्तिर्वर्तते इति भक्तः भक्ता नाम कः अर्थः भक्तिः अस्य अस्ति इति भक्तः इति निष्पन्नम् अयं शब्दः भक्तः कं प्रति वर्तते अस्मिन् विष्णुं प्रति वर्तते अतः विष्णु इत्यस्य विष्णुविषयकभक्तिमान् विष्णुविषयकभक्तिमान् नाम विष्णुविषयकभक्तिं प्राप्तः इति निरूपणम् अधुना अत्र विद्यमानेन प्रति परि अनु एतेषु येन केनापि बोध्यते अतः कर्मप्रवचनीयसंज्ञा कर्मप्रवचनीययुक्ते द्वितीया भक्तिरूपविशेषप्रकारं प्राप्तवान् इति भक्तः विष्णुं प्रति नाम भक्तिरूपविशेषं प्रकारं प्राप्तवान् इति प्राप्तः इति अत्र अर्थः सः अनुना उच्यते इति कृत्वा अथवा प्रति परि अनु एतेषु येन केनापि उच्यते इति कृत्वा तेषां कर्मप्रवचनीयमिति नामधेयं तस्मिन् अर्थे का विभक्तिः द्वितीया विभक्तिः एवं इत्थं भूताख्यान इत्यस्य अर्थः भागः भागः नाम कः अर्थः भागः नाम जानन्ति खलु सामान्यतया लोके प्रसिद्धः एव अर्थः भागः नाम स्वीकार्यः अंशः तस्मिन् अर्थे प्रति परि अनु एतेषामपि कर्मप्रवचनीयसंज्ञा भागार्थे तस्य स्वामी इति अर्थः विवक्षितः अत्र भाग इत्यनेन एतस्य अंशस्य स्वीकार्यस्य अंशस्य स्वामी कश्चन इति विवक्षा तस्मिन् अर्थे प्रति परि अनु एतेषां कर्मप्रवचनीय इति नामधेयम् भागः अस्य अस्ति इति भागः अत्र भागः नाम भागः अस्य अस्ति इत्यर्थः मतुपर्থাः सर्वेपि मतुप्रत्ययः न भवति परन्तु मतुप् अर्थे अन्यः कश्चन प्रत्ययः अस्ति अर्षादिभ्यो अच् इति सूत्रेण अच् इति प्रत्ययः कृतः अतः भागः नाम भागः अस्य अस्ति इति भागः नाम एतस्य अंशस्य अयं स्वामी इति अर्थः उदाहरणं लक्ष्मीः हरिं प्रति हरिम् अनु हरिं परि इति उदाहरणं लक्ष्मीः हरिं प्रति हरिम् अनु हरिं परि अत्र भागरूपार्थे द्योते प्रति परि अनु एतेषां त्रयाणामपि कर्मप्रवचनीयसंज्ञा कः अर्थः लक्ष्मी हरेः अंशः वर्तते इति अर्थः हरिः अस्याः स्वामी इति अर्थः हरेर्भागः उक्तं खलु अत्र हरेः भागः इत्यर्थः अनन्तरं वीप्सायां वीप्सा नाम का वीप्सा व्याप्तुं कात्स्न्येन सम्बद्धम् इच्छा व्याप्तुं कात्स्न्येन सम्बद्धम् इच्छा एव वीप्सा अर्थात् पूर्णरूपेण सम्बद्धुम् इच्छा या भवति तस्य वीप्सा इति व्यवहारः पूर्णरूपेण सम्बद्धुम् इच्छा वृक्षं वृक्षं प्रतिसिञ्चति वृक्षं वृक्षम् अनुसिञ्चति वृक्षं वृक्षं परिसिञ्चति इति उदाहरणानि दत्तानि अत्र
वृक्षं वृक्षं प्रति सिञ्चति नाम एकं वृक्षं सिञ्चति इति नास्ति अर्थः। यावन्तः तत्र वृक्षाः सन्ति तावन्तः वृक्षाः अत्र सेचनक्रियां प्राप्नुवन्ति इत्यर्थः। सर्वान् वृक्षान् सिञ्चति इत्यर्थः। वृक्षं वृक्षं प्रति सिञ्चति नाम सर्वानपि वृक्षान् सिञ्चति। अत्र वीप्सा अर्थः वर्तते। वीप्सायां सर्वदा द्वित्वं भवति, अतः वृक्षं वृक्षम् इति द्वित्वं दृश्यते। तथा वीप्सा नाम कार्त्स्न्येन सम्बन्धुम् इच्छा। कार्त्स्न्येन नाम सम्पूर्णं सम्बन्धुम् इच्छा एव वीप्सा इति उच्यते। तस्मिन् अर्थे द्योत्ये प्रति परि अनु एतेषां त्रयाणामपि कर्मप्रवचनीयमिति नामधेयम्। तेन कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया विभक्तिः। अतः वृक्षं वृक्षं प्रति सिञ्चति, वृक्षं वृक्षम् अनुसिञ्चति, वृक्षं वृक्षं परिसिञ्चति इति। अत्र उपसर्गत्वाभावात् न षत्वम्। येषु किं परिषिञ्चति। अत्र उपसर्गत्वाभावात् सिञ्चति इति यः धातुः वर्तते तत्र वस्तुतः उपदेशावस्थायां पाणिनिः यदा धातुपाठे वदति तथा ष इति मूर्धन्यषकारसहितम् उपदेशं करोति। यथा पूर्वं सीता इति शब्दस्य निष्पत्तौ अस्माभिः दृष्टं धातोः आदौ विद्यमानस्य मूर्धन्यषकारस्य दन्त्यसकारादेशः भवति इति। तथा अत्रापि धातोः अस्य धातोः आदौ ष इति मूर्धन्यः एव आसीत्। तस्य अनन्तरं धात्वादेः शहसः इति सूत्रेण दन्त्यसकारादेशः कृतः। तेन सिञ्चति इति रूपं निष्पन्नम्। अत्र एवं धातोः उपदेशावस्थायां मूर्धन्यो षकारेण उपदेशः, तदनन्तरं तस्य दन्त्यसकारत्वेन परिणामः। एवं किमर्थम् इति चेत् यत्र उपदेशावस्थायां मूर्धन्यषकारः भवति तस्य पुनः दन्त्यसकारादेशेन यः सा श्रूयते सः सकारः आदेशसकारः भवति। सः सकारः कः भवति? आदेशसकारः। यथा अत्र वयं सिञ्चति इत्यत्र पूर्वं विद्यमानस्य मूर्धन्यषकारस्य स्थाने दन्त्यसकारादेशेन वयम् एकम् आदेशसकारं पश्यामः। यदि अयम् आदेशसकारः भवति तर्हि पूर्वं यदि इण् प्रत्याहारवर्णः अस्ति तदनन्तरं विद्यमानस्य आदेशसकारस्य प्रत्ययसकारस्य वा मूर्धन्यषकारादेशः भवति इति पुनः पाणिनिः इण्कोः इति अधिकारे षत्वविधानं करोति। इदं सर्वं कदा भवति? यदि अयं सकारः प्रत्ययसकारः अथवा मूर्धन्यसकारः स्यात्। अयं च आरम्भादेव दन्त्यसकारः स्यात् तर्हि आदेशेनागतः अपि न, एवं प्रत्ययसकारोऽपि न इति कृत्वा एतस्य एवं ष इति आदेशः न स्यात्। परन्तु अयम् आदेशः क्वचिदिष्टः। तत्र षकारादेशप्राप्तये किं वदति? उपदेशावस्थायामेव मूर्धन्यषकारं वदति। तेन तस्य स्थाने आदेशत्वेन दन्त्यसकारं करोति। पुनः तस्य निमित्ते विद्यमाने मूर्धन्यादेशं करोति। तथा अत्र निमित्तं किं नाम सिञ्चति इति सकारस्य मूर्धन्यादेशे उपसर्गे इकारः अपेक्षितः। अत्र अनु प्रति परि एतेषु सर्वेषु अपि इक् प्रत्याहारवर्णाः सन्ति। अतः अनन्तरं विद्यमानस्य अस्य सकारस्य मूर्धन्यषकारादेशः स्यात्, परन्तु न भवति। किमर्थं न भवति? एतेषाम् उपसर्गसंज्ञाभावात्। उपसर्गसंज्ञा अस्ति चेदेव तत्र यदि इक् प्रत्याहारवर्णः तर्हि अनन्तरं विद्यमानस्य अस्य
आदेशसकारस्य मूर्धन्यादेशः स्यात् एतेषाम् उपसर्गसंज्ञायाः अभावात् अनन्तरं विद्यमानस्य दन्त्यसकारस्य मूर्धन्यादेशः न भवति। अतः एव वदति अत्र उपसर्गत्वाभावान्न षत्वम् प्रति परि अनु एतेषाम् उपसर्गत्वाभावात् न षत्वं सिञ्चति इत्यत्र सकारस्य मूर्धन्यादेशः न। येषु किम् येषु नाम प्रति परि अनु एतेष्वेव किमर्थम् इति चेत् अन्यत्र अन्येषु अर्थेषु प्रति परि अनु एतेषां लक्षणादिषु अर्थेषु एव कर्मप्रवचनीयसंज्ञा एतेभ्यः भिन्नः यदि अर्थः तर्हि तत्र कर्मप्रवचनीयसंज्ञा नास्ति। कर्मप्रवचनीयसंज्ञा नास्ति चेत् उपसर्गसंज्ञा भवति। उपसर्गसंज्ञा भवति चेत् सकारस्य षकारादेशोऽपि भवति। अतः परिषिञ्चति इति निष्पन्नम् इति सकारस्य षकारादेशसहितं रूपं दर्शयति। एतस्य इतोपि विवरणं बालमनोरमा व्याख्यां सर्वमपि वयं श्वः पठिष्यामः।